श्रीगुरुभ्यो नमः हरिः ओ स्फुटं स्फटिकसप्रभं स्फुटितहाटकश्रीजटं शशाङ्कदलशेखरं कपिलफुल्लनेत्रत्रयम् तरक्षुवरकृत्तिमद्भुजगभूषणं भूतिमत् कदानुषितिकण्ठतेव पुरवेक्षते वीक्षणं त्रिलोचनविलोचने लसति ते ललामाहिते स्मरो नियमघस्मरो नियमिनामभूद्भस्मसा स्वभक्तिलतया वशीकृतवती सतीयं सती स्वभक्तवशगो भवानपि वशी प्रसीदप्रभो महेशमहितोऽसि तत्पुरुषपूरुषाग्र्यो भवान् अघोररिपुघोरते नवमवामदेवाञ्जलिः नमः सपदि जातते त्वमिति पञ्चरूपोचितः प्रपञ्चय च पञ्चबृह्ममनस्तमस्ताडय रसाघनरसानलानिलवियद्विवस्वद्विधु प्रयष्टृषु निविष्टमित्यज भजामि मूर्त्यष्टकं प्रशान्तमुतभीषणम् भुवनमोहनं चेत्यहो वपुंषि हम भिदे। विमुक्तिपरमाध्वनां तव षडध्वनामास्पदं पदं निगमवेदिनो जगति वामदेवादयः कथञ्चिदुपशिक्षिता भगवतैव संविद्रते वयं तु विरलान्तराः कथमुमेश तन्मन्महे कठोरितकुठारया ललितशूलया बाहया रणड्डमरया स्फुरद्धरिणया सखट्वाङ्गया चलाभिरचलाभिरप्यगणिताभिरुन्नृत्यतः चतुर्दश जगन्ति ते जय जयेत्यजुर्विस्मयम् पुरुत्रिपुररन्धनं विविध दैत्यविध्वंसनं पराक्रमपरम्परा अपि परा न ते विस्मयः अमर्षबलहर्षितक्षुभितवृत्तनेत्रोज्ज्वल ज्वलज्ज्वलन चलभितं हि लोकत्रयम् सहस्रनयनो गुहः सहस्ररश्मिर्विधुः बृहस्पतिरुताः पतिः भवत्पदपरायणा भवत्पदपरायणाश्रियमिमाम गुःप्रार्थिना भवान् सुरतरुर्दृशं तिश शिवां शिवावल्लभ तव प्रियतमादतिप्रियतमं सदैवान्तरं पयस्युपहितं घृतं स्वयमिव श्रियो वल्लभं विभिद्य लघुबुद्धय स्वपरपक्षलक्षायितम् पठन्ति हि लुठन्ति ते शठहृदः शुण्ठिता विलासनिलयश्चिता तव शिरस्ततिर्मालिका कपालमपि ते करे त्वमशिवोऽस्यनन्तर्धिया तथापि भवतः पदम् शिव शिवेत्यदो जल्पता अकिञ्चन न किञ्चन त्वमेव किल सकलकाममापूरयन् अपित्रिनयनः सदा वहसि चात्रिनेत्रोद्भवम् विषं विषधरान् दधत्पिभसितेन चानन्दवान् विरुद्धचरितोचिता जगदधीशते भिक्षुता नमः शिव शिवा शिवा शिव शिवार्धकृन्ता शिवा शिवा शिवम् नमो हर हरा हरा हर हरान्तरीं मे नमो भवभवा भवप्रभवभूतये सम्पदा नमो मृड नमो नमो नम उमेश तुभ्यं नमः सतां श्रवणपद्धतिं सरतु सन्नतोक्तेत्यसौ शिवस्य करुणाङ्कुरात् प्रतिकृतात् सदा सोदिता इति प्रथितमानसो व्यथितनाम नारायणः शिवस्तुतिमिमां शिवां लिकुचसूरिसूनुः सुधी इति श्रीनारायणपण्डिताचार्यविरचिता शिवस्तुतिः समाप्ता हरी ही ओ